மைக் எடுத்துங்க, மைக் எடுத்து கோபால் கிட்ட வைங்க. ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीः यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथ प्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषताम् कांसोऽस्मितां हिरण्यप्राकारामार्द्रां दुरन्तीं नृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टां उदारां तां पद्मिनीमीं शरणं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ भिन्नः तस्य फलानि पदानुदन्तु मायान्धरायाश्च भाग्या लक्ष्मीः उपैतु मां देवतः कीर्तिश्च मणिनादः प्रादुर्भूतोऽस्मि रात्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णुत मे गृहात् गन्धद्वारान् नित्यपुष्टान् गणेशनेः ईश्वरीं सर्वभूतानां दामिहोपक्वजे श्रियम् मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मगिश्रेश्रयदाङ्गशः कर्दमेन प्रजाभूता मगिसम्भव कर्दमा श्रियं वाचकमे कुले मातरं पद्ममालिनी आपसृजन्तु स्निग्धानि जिघ्रीतवद मे गृहे च देवीं मातरं श्रियं वाचकमे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यः करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीः यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम् स्वाहा। महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्यै चण्डिका परमेश्वर्या इदन्न मम। महापूर्णाहुति। कटरामा धूपदीप नैवेद्यத்துக்கு அங்க ரெடி பண்ண சொல்லி ஏரியாவுக்கு. அடுத்தது இந்த பூர்ணாகுதி ஆன உடனே தூபதீப நைவேத்தியம். இவ யார் எடுத்து தரா தெரிஞ்சவா? நாகுன்னா இந்த பக்கம் வந்துருங்க. சொல்ல சொல்ல எடுத்து அவங்ககிட்ட கொடுக்கணும்ண்ணா. புஷ்பா எங்க? ரெண்டு தாம்பா. ஒரு தாம்பாளத்தை எடுத்து கையில் காமிங்க. ஒரு தாம்பாளத்தை எடுத்து கையில் காமிங்க. என்ன கேள்வியே கேட்க. அம்பாளுக்கு ஷோடசோபசாரம் எல்லா திரவியங்கள்னாலையும் ஷோடசோபசாரம் நடந்து தபசாஜ்வலந்தீம் வைரோஜனீம் கர்மஃலேஷு துஷ்டாம் दुर्गां देवीं शरणमहं प्रपद्ये सुतरसुतरसे नमः। नमो देव्यै महादेव्यै शिवायै सततं देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकर्ते भद्रायै निगतां प्रणतास्मदां ऐं ह्रीं क्लीं चामुण्डायै विच्चे चण्डिका परमेश्वर्यै नमः। नवरत्नसिंहासनं समर्पयामि। ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकर्ते भद्रायै निगताः प्रणतास्मदां ऐं ह्रीं क्लीं चामुण्डायै विच्चे पाद्यं कल्पयामि नमः स्वाहा। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकर्ते भद्रायै निगताः प्रणतास्मदां ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे अर्घ्यं कल्पयामि नमः स्वाहा। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकर्ते भद्रायै निगताः प्रणतास्मदां ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे आचमनीयं कल्पयामि नमः स्वाहा। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकर्ते भद्रायै निगताः प्रणतास्मदां ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे मधुपर्कं कल्पयामि नमः स्वाहा। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकर्ते भद्रायै निगताः प्रणतास्मदां ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्नानं कल्पयामि नमः स्वाहा। ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकर्ते भद्रायै निगताः प्रणतास्मदां ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे எடுத்து எது போடணுமோ அது மட்டும். ஓம் யுவா சுவாசாः परिवीतागात् सौश्रेयान् भवति जायमानः तन्धीरासः कवयमुन्नयन्ति स्वाधियो मनसा देवयन्तः युवं वस्त्राणि पीवसा वसाथे युवोरच्छिद्राहन्तवो हसर्गाः अवादिरतमरतानि विश्वा तेन मित्रा वरुणा सजेथे। ओम ओम मा ब्रह्मकीटजननी वर्णाश्रम विधायिनी पुण्या पुण्यफलप्रदे श्रुतिसेवन्त सिन्दूरीकृत पादाब्जधूलिके सकलागम सन्दोह शुक्ति सम्पुटमौक्तिके पुरुषार्थ प्रदायिनी ललिता परमेश्वर्यै नमः। सकञ्चुकं वस्त्रं समर्पयामि नमः स्वाहा। அதிகாரம் எங்கிட்ட விடுங்க, பிரிச்சு தரையில. ஓம் ஸ்ரீமாதா ஸ்ரீ மகாராஜ்ஞி ஸ்ரீமத்சிம்ஹாசனேஸ்வரி சகலகுண்ட தேவகார்ய சமுத்யதா ஜயந்தி மங்களா காளி பத்ரகாளி கபாலினி துர்கா க்ஷமா சிவா தாத்ரி ஸ்வாஹா ஸ்வதா நமோஸ்துதே. சண்டிகா பராபட்டாரிகாயை நமஹ. सकञ्चुकं रक्तवस्त्रं समर्पयामि नमः स्वाहा। ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै निगताः प्रणतास्मदाम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे। ॐ यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत्सहजं पुरस्तात् आयुष्यमग्र्यं प्रतिमुञ्च शुभ्रं बलमस्तु तेजः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे महाकाल्यै नमः। उपवीतं कल्पयामि नमः स्वाहा। ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै निगताः प्रणतास्मदाम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते। महाकाल्यै नमः। चण्डिका पराभट्टारिकायै नमः। माङ्गल्यं समर्पयामि नमः स्वाहा। ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृते भद्रायै निगताः प्रणताः स्मताम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्छे पराभट्टारिकायै नमः। मङ्गलद्रव्यं हरिद्रां समर्पयामि नमः स्वाहा। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकटे भद्रायै निगताः प्रणताः स्मताम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे दिव्यपरिमळगन्धान् समर्पयामि नमः स्वाहा। नमः प्रकटे भद्रायै निगतां प्रणताः स्मताम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे हरिद्रा कुङ्कुमं समर्पयामि नमः स्वाहा। महादेव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकटे भद्रायै निगताः प्रणताः स्मताम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ऐं ह्रीं क्लीं चामुण्डायै विच्चे पराभट्टारिकायै चण्डिका परमेश्वर्यै नमः। मङ्गलद्रव्यं समर्पयामि नमः स्वाहा। ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृते भद्रायै निगतां प्रणताः स्मताम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे चण्डिका परमेश्वर्यै नमः। पुष्पावती प्रसोवती फलनीरफलाभुता अश्वायव सजित्परीर्वीरुधः पारहिष्णवः। ॐ ह्रीं क्लीं चामुण्डायै विच्छे ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकटे भद्रायै निगतां प्रणताः स्मताम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्छे चण्डिका परमेश्वरी देव्यै नमः। पुष्पैः पूजय समर्पयामि। जय जया वर्णाश्रम विधायिनी जय जया निजाज्ञारूप निगमे जय जया पुण्य फलप्रदे जय जया श्रुतिसीमन्त सिन्दूरीकृत पादाब्ज धूलिके जय जया वर्णाश्रम विधायिनी जय जया कामाक्षी जय जया महाकाली जय जया महालक्ष्मी जय जया महासरस्वती जय जया चण्डिका परमेश्वरिकायै नमः। कमल कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः नमः। महादेव्यै शिवायै सततं नमः। नमः प्रकटे भद्रायै निगताः प्रणताः स्मताम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्छे। எடுத்து போடு கையால। दशाङ्गो गुग्गुलो धूपः सुगन्धः सुमनोहरः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। परमेश्वर्यै नमः। गुग्गुलु धूपं समर्पयामि नमः स्वाहा। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकटे भद्रायै निगताः प्रणताः स्मताम्। ॐ परमेश्वर्यै नमः। मङ्गलदीपं कल्पयामि नमः स्वाहा। இது மஞ்சக்கிழங்கு கொடுக்கலையே। ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकटे भद्रायै निगताः प्रणताः स्मताम्। இப்போ நிவேதனங்கள்லாம் கொடுங்க வரிசையா, பழங்கள் திரவியங்கள் இதெல்லாம்। தானியம் கொடுங்கோ, அப்புறம் பழம், அப்புறம் நிவேதனம். அது அதெல்லாம் மந்திர பருப்பெல்லாம். ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै निगताः प्रणताः स्मताम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्छे दण्डिका परमेश्वर्यै नमः। नमः। विशेषभक्ष्यद्रव्याणि समर्पयामि नमः स्वाहा। ॐ मधुवातारतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवगोरजः मधुद्योरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागोऽस्तु सूर्यः माध्वीर्गावो भवन्तु नः। मधु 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 नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै निगतां प्रणतास्मताम्। महाकाली महालक्ष्मी महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्यै चण्डिका परमेश्वर्यै नमो नमः। भक्ष्यविशेषान् समर्पयामि नमः स्वाहा। जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। महाकाल्यै नमः। फलविशेषान् समर्पयामि नमः स्वाहा। महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै निगतां प्रणतास्मताम्। पराभट्टारिकायै नमः। ॐ ऐं ह्रीं समर्पयामि नमः स्वाहा। फलनेर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानो मुञ्चन्त्वगोहतः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्छे दण्डिका परमेश्वर्यै नमः। फलसमूहानि समर्पयामि। ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै निगताः प्रणताः स्मताम्। ॐ ऐं ह्रीं नमः। महाचण्डिका परमेश्वर्यै नमः। ताम्रबीजानि समर्पयामि नमः स्वाहा। लाजैर्जुहोति आदित्यानां वा एतद्रूपं यल्लाजाः यल्लाजैर्जुहोति आदित्यानेव तत्प्रीणाति। ॐ ऐं ह्रीं परमेश्वर्यै नमः। लाजान् समर्पयामि नमः महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै निगताः प्रणताः स्मताम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्छे दण्डिका परमेश्वर्यै नमः। ॐ मधुवातारतायते मधुक्षरन्ति सिन्धवः माध्वेर्नः सन्तोषधीः मधुनक्तमुतोषधि मधुमत्पार्थिवगोरजः मधुद्योरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागोऽस्तु सूर्यः माध्वीर्गावो भवन्तु नः। मधु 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 चण्डिका परमेश्वर्यै नमः। मधु समर्पयामि नमः स्वाहा। ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै निगताः प्रणताः स्मताम्। पूगीफलसमायुक्तं नागवल्लीदलैर्युतं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यताम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे चण्डिका परमेश्वर्यै नमः। कर्पूरताम्बूलं समर्पयामि नमः स्वाहा। नमो देव्यै निगताः प्रणताः स्मताम्। कर्पूरताम्बूलं समर्पयामि नमः स्वाहा। ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै निगताः प्रणताः स्मताम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्छे चण्डिका परमेश्वरी देव्यै नमः। नमः स्वाहा। जगदम्बार्पणमस्तु। ॐ हुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति। अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति। जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः स नः परिषदति दुर्गाणि विश्वानामेव सिन्धुन्दुरिताद्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टा दुर्गा देवीं शरणमहं प्रपद्ये सुतरथितरथे नमः। अग्ने त्वं पारगानव्या अस्मान् स्वस्तिभिरति दुर्गाणि विश्वाः पोश्च पृथ्वी बहुला न उर्वे भवातोकागतनया गजयोः विश्वानि नो दुर्गः जातवेदस्सिंहन्ननावातुरितातिपर्षे अग्ने अत्रिवन्मनसा घृणानोऽस्माकं बोध्यविदातनूनाम् प्रतनाजितगोदहमानमुग्रमग्निमोहवेम परमात् सधस्थात् सरपरिषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नाजिकमेद्याधरेषु साञ्जाग्ने सर्वं विप्रयत्वात्मभ्यञ्जनो भगवागजत्त गोभिर्जुष्टभगिजो निषिक्तं तवेन्द्रविष्णोरनु नागस्य पृष्ठमभिदम्बदानो वैष्णवीं लोकैहमादयन्तां हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह तां महावह जातवेदो लक्ष्मीमनमग यो दीक्षामतिरे जगति सप्ताहं प्रचरन्ति सप्तवीर्षण्या प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति। अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति। देवदेवोत्तमाय देवता सार्वभौमाय अखिलाण्डकोटि ब्रह्माण्ड नायिकायै साङ्गायै सायुधायै सवाहनायै रक्तपरिवारायै सर्वालङ्कारभूषितायै सर्वाभीष्टप्रदायिन्यै कर्तुमकर्तुमन्यथा कर्तुमपि समर्थायै श्री ब्रह्मविष्णुशिवात्मिकायै त्रिकालज्ञानसम्पन्नायै श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्यै श्रीचण्डिका पराभट्टारिकायै नमो नमः। गन्धपुष्पाक्षतकुङ्कुमफलताम्बूलसहितां महापूर्णाहुतिं समर्पयामि नमः स्वाहा। जगदम्बा चण्डिका परमेश्वर्या इदं नमः। ओम सप्तते अग्ने समिधः सप्त जिह्वा सप्त ऋषयः सप्त धाम प्रियाणि सप्त होत्रा सप्त धात्वा गजं सप्त योनेरावृणस्वाघृतेन स्वाहा। अग्नये सप्तपद इदं नमः। ओम कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। वाग्देव्यै च विद्महे ब्रह्मपत्नी च धीमहि तन्नो वाणी प्रचोदयात्। महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्यै चण्डिका परमेश्वर्यै नमो नमः। कर्पूरनीराजनं दर्शयामि। नारायण। ॐ पञ्चहोतो हवैनामैषः एतं पञ्चहोतो। सन्तम् पञ्चहोतेत्याचक्षते परोक्षेण परोक्षप्रियाय आत्मन्नात्मन्नित्यामन्त्रयत ये च सभ्याः सभासदः तानिन्द्रिजावदः कुरु सर्वमाजुरुपहसता अहे बुद्ध्रयमन्त्रं मे गोपाय यमृषयत्रैविदाविदुहारजस्सामानगजो साहिश्रीरमृता सदा। हवै नामैषः तं वाजेतं पञ्चहोतकं सन्तं पञ्चहोतेत्यादक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयत। चण्डिका परमेश्वर्यै नमः।